एकोनचत्वारिंशः सर्गः हनूमत्सन्देशः। मणिम् दत्त्वा ततः सीता हनुमन्तमथाब्रवीत् अभिज्ञानमभिज्ञातम् एतद् रामस्य तत्त्वतः। मणिम् तु दृष्ट्वा रामो वै त्रयाणाम् संस्मरिष्यति वीरो जनन्या मम च राज्ञो दशरथस्य च। स भूयस्त्वम् समुत्साहश्चोदितो हरिसत्तमा अस्मिन् कार्यसमारम्भे प्रचिन्तय यदुत्तरम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणम् हरिसत्तमा तस्य चिन्तययो यत्नो दुःखक्षयकरो भवेत्। हनुमन् यत्नमास्थाय दुःखक्षयकरो भव स तथेति प्रतिज्ञाय मारुतिर्भीमविक्रमः शिरसा वन्द्य वैदेहीम् गमनायोपचक्रमे। ज्ञात्वा सम्प्रस्थितम् देवी वानरम् मारुतात्मजम् बाष्पगद्गदया वाचा मैथिली वाक्यमब्रवीत्। कुशलम् हनुमन् ब्रूयाः सहितौ रामलक्ष्मणौ सुग्रीवम् च सहामात्यम् वृद्धान् सर्वांश्च वानरान्। ब्रूयास्त्वम् वानरश्रेष्ठ कुशलम् धर्मसंहितम् यथा स च महाबाहुः माम् तारयति राघवः। अस्माद्दुःखाम्बुसंरोधात् त्वम् समाधातुमर्हसि जीवन्तीम् माम् यथा रामः सम्भावयति कीर्तिमान्। तत्तथा हनुमन्वाच्यो वाचा धर्ममवाप्नुहि नित्यमुत्साहयुक्ताश्च वाच श्रुत्वा त्वयेरिताः। वर्धिष्यते दाशरथेः पौरुषम् मदवाप्तये मत्सन्देशयुता वाचः त्वत्तः श्रुत्वैव राघवः। पराक्रमे मतिम् वीरो विधिवत् संविधास्यति। सीताया वचनम् श्रुत्वा हनुमान् मारुतात्मजः शिरस्यञ्जलिमाधाय वाक्यमुत्तरमब्रवीत्। क्षिप्रमेष्यति काकुत्स्थो हरिवृक्षप्रवरैर्वृतः यस्ते युधि विजित्याशीञ्छोकम् व्यपनयिष्यति। न हि पश्यामि मर्त्येषु नामरेष्वसुरेषु वा यस्तस्य क्षिपतो बाणान् स्थातुमुत्सहते ग्रतः। अप्यर्कमपि पर्जन्यम् अपि वैवस्वतम् यमम् स हि सोढुम् रणे शक्तः तव हेतोर्विशेषतः। स हि सागरपर्यन्ताम् महीम् शासितुमर्हति त्वन्निमित्तो हि रामस्य जयो जनकनन्दिनी। तस्य तद्वचनम् श्रुत्वा सम्यक् सत्यम् सुभाषितम् जानकी बहुमेनेथ वचनम् चेदमब्रवीत्। ततस्तम् प्रस्थितम् सीता वीक्षमाणा पुनः पुनः भर्तृस्नेहान्वितम् वाक्यम् सौहार्दादनुमानयत्। यदि वा मन्यसे वीर वसैकाहमरिन्दमा कस्मिंश्चित् संवृते देशे विश्रान्तश्वो गमिष्यसि। मम चैवाल्पभाग्यायाः सान्निध्यात् तव वानरा अस्य शोकस्य महतो मुहूर्तम् मोक्षणम् भवेत्। गते हि हरिशार्दूल पुनरागमनायतु प्राणानामपि सन्देहो मम स्यान्नात्र संशयः। तवादर्शनजः शोको भूयो माम् परितापयेत् दुःखाद्दुःखपरामृष्टाम् दीपयन्निव वानरा। अयम् च वीरसन्देहः तिष्ठतीव ममाग्रतः सुमहांस्त्वत्सहायेषु हरिवृक्षेषु हरीश्वरा। कथम् नु खलु दुष्पारम् तरिष्यन्ति महोदधिम् तानि हरिवृक्षसैन्यानि तौ वानरवरात्मजौ। त्रयाणामेव भूतानाम् सागरस्यास्य लङ्घने शक्तिः स्याद् वै न ते यस्य तव वा मारुतस्य वा
तदस्मिन् कार्यनिर्योगे वीरैवं दुरतिक्रमे किं पश्यसि समाधानम् त्वं हि कार्यविदां वरः काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्न यशस्यस्ते बलोदयः बलैः समग्रैर्यदि मां रावणं जित्य संयुगे विजयी स्वपुरीं यायात् तत्तु मे स्याद्दशस्करम् शरैस्तु संकुलां कृत्वा लङ्कां परबलार्दनः मां नयेद्यदि काकुत्स्थः तत्तस्य सदृशं भवेत् तद्यथा तस्य विक्रान्तम् अनुरूपं महात्मनः भवेदाहवशूरस्य तथा त्वमुपपादय तदर्थोपहितं वाक्यं सहितं हेतुसंहितं निशम्य हनुमान् शेषं वाक्यमुत्तरमब्रवीत् देवि हर्युक्षसैन्यानाम् ईश्वरप्लवतां वरः सुग्रीवः सत्त्वसम्पन्नः तवार्ते कृतनिश्चितः सवानरसहस्राणाम् कोटिभिरभिसंवृतः क्षिप्रमेष्यति वैदेही राक्षसानाम् निबर्हणः तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः मनःसङ्कल्पसम्पाता निदेशे हरयस्थिताः येषाम् नोपरिनाधस्तात् न तिर्यक्सज्जते गतिः न च कर्मसु सीदन्ति महत्स्वमिततेजसः असकृत्तैर्महोत्साहैः ससागरधराधरा प्रदक्षिणीकृता भूमिः वायुमार्गानुसारिभिः मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः मत्तः प्रत्यवरः कश्चित् नास्ति सुग्रीवसन्निधौ अहं तावदिह प्राप्तः किं पुनस्ते महाबलाः न हि प्रकृष्टा प्रेष्यन्ते हीतरे जनाः तदलं परितापेन देवि शोको व्यपैतु ते एकोत्पातेन ते लङ्कां येष्यन्ति हरियूथपाः मम पृष्ठगतौ तौ च चन्द्रसूर्याविबोधितौ त्वत्सकाशं महासत्त्वौ नृसिंहावागमिष्यतः तौ हि वीरो नरवरौ सहितौ रामलक्ष्मणौ आगम्य नगरीं लङ्कां सायकैर्विधमिष्यतः सगणं रावणं हत्वा राघवो रघुनन्दनः त्वामादाय वरारोहे स्वपुरं प्रति यास्यति तदाश्वसि हि भद्रं ते भवत्वं कालकाङ्क्षिणी न चिराद्रक्ष्यसे रामं प्रज्वलन्तमिवानलम् निहते राक्षसेन्द्रेऽस्मिन् सपुत्रामात्यबान्धवे त्वं समेष्यसि रामेण शशाङ्केनेव रोहिणी क्षिप्रं त्वं देवि शोकस्य पारं यास्यसि मैथिली रावणं चैव रामेण निहतं द्रक्ष्यसे चिरात् एवमाश्वास्य वैदेहीं हनुमान् मारुतात्मजः गमनाय मतिं कृत्वा वैदेहीं पुनरब्रवीत् तमरिघ्नं कृतात्मानं क्षिप्रं द्रक्ष्यसि राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपस्थितम् नखदंष्ट्रायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वारणेन्द्राभान् क्षिप्रं द्रक्ष्यसि संगतान् शैलाम्बुदनिकाशानां लङ्कामलयसानुषु नर्दतां कपिमुख्यानाम् अचिराच्छ्रोष्यसि स्वनम् स तु मर्मणि घोरेण ताडितो मन्मथेषुणा न शर्म लभते रामः सिंहार्दित इव द्विपः मारुदो देवि शोकेन मा भूत्ते मनसो प्रियम् शचीवपत्या शक्रेण भर्त्रा नाथवतीह्यसि रामाद्विशिष्टकोऽन्योऽस्ति कश्चित् सौमित्रिणा समः अग्निमारुतकल्पौ तौ भ्रातरौ तव संश्रयौ नास्मिंश्चिरं वत्स्यसि देवि देशे रक्षो गणैरध्युषितेति रौद्रे न ते चिरादागमनं प्रियस्य
क्रमस्य मत्सङ्गमकालमात्रम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये 24सहस्रिकायाम् संहितायाम् सुन्दरकाण्डे हनुमत्सन्देशो नाम 140 सर्गः।